चतुर्थावर्णे शम्भोः पूजितश्चानुगैः सः शिवप्रियः शिवासक्तः शिवपादार्चने रतः सत्कृत्य शिवयोराज्ञां समेदिष्टो मङ्गलं दिवाकर षडङ्गानि दीप्ताद्याश्चाष्टशक्तयः आदित्यो भास्करो भानुरविश्चेत्यनुपूर्वशः अर्को ब्रह्मा तथा रुद्रो विष्णुश्चादित्यमूर्तयः विस्तरा सुतरा बोधिन्याप्यायिन्यपराः पुनः विस्तरा सुतरा बोधिन्याप्यायिन्यपराः पुनः उषा प्रभा तथा प्रज्ञा संध्या चेत्यपि शक्तयः सोमादिकेतुपर्यन्ता ग्रहाश्च शिवभाविताः शिवयोराज्ञया नुन्ना मङ्गलं प्रदिशन्तु मे अथवा द्वादशादित्यास्तथा द्वादश शक्तयः ऋषयो देवगन्धर्वाः पन्नगा अप्सरसां गणाः ग्रामण्यश्च तथा यक्षा राक्षसाश्चासुरास्तथा सप्त सप्त गणाश्चैते सप्तच्छन्दोमया हयाः वालखिल्यादयश्चैव सर्वे शिवपदार्चकाः सत्कृत्य शिवयोराज्ञां मङ्गलं प्रदिशन्तु मे ब्रह्माथ देवदेवस्य मूर्तिर्भूमण्डलाधिपः चतुःषष्टिगुणैश्वर्यो बुद्धितत्त्वे प्रतिष्ठितः निर्गुणो गुणसङ्कीर्णस्तथैव गुणकेवलः अविकारात्मको देवस्ततः साधारणः पुरः असाधारणकर्मा च सृष्टिस्थितिलयक्रमात् भुवं त्रिधा चतुर्धा च विभक्तः पञ्चधा पुनः चतुर्थावर्णे शम्भो पूजितश्च सहानुगैः शिवप्रियः शिवासक्तः शिवपादार्चने रतः सत्कृत्य शिवयोराज्ञां समेदिष्टो मङ्गलं हिरण्यगर्भो लोकेशो विराट्कालश्च पूरुषः सनत्कुमारः सनकः सनन्दश्च सनातनः प्रजानां पतयश्चैव दक्षाद्या ब्रह्मसूनवः एकादश सपत्नीका धर्मसङ्कल्प एव च शिवार्चनरताश्चैते शिवभक्तिपरायणाः शिवाज्ञावशगाः सर्वे दिशन्तु मम मङ्गलं चत्वारश्च तथा वेदास्येतिहासपुराणकाः धर्मशास्त्राणि विद्याभिर्वैदिकीभिः समन्विताः परस्परविरुद्धार्थाः शिवप्रकृतिपादकाः सत्कृत्य शिवयोराज्ञां मङ्गलं प्रदिशन्तु मे अथ रुद्रो महादेवः शम्भोर्मूर्तिर्गरीयसी वाहनेयमण्डलाधीशः पौरुषैश्वर्यवान् प्रभुः शिवाभिमानसम्पन्नो निर्गुणस्त्रिगुणात्मकः केवलं सात्विकश्चापि राजसश्चैव तामसः अविकाररतः पूर्वं ततस्तु समविक्रियः असाधारणकर्मा च सृष्टयादिकरणात् पृथक् ब्रह्मणोऽपि शिरश्छेत्ता जनकस्तस्य तत्सुतः जनकस्तनयश्चापि विष्णोरपि नियामकः बोधकश्च तयोर्नित्यम् अनुग्रहकरः प्रभुः
अण्डस्यान्तर्बहिर्वर्ती रुद्रो लोकद्वयाधिपः शिवप्रियः शिवासक्तः शिवपादार्चने रतः शिवस्याज्ञां पुरस्कृत्य स मे दिष्टु मङ्गलम् तस्य ब्रह्म षडङ्गानि विद्ये शान्तं तथाष्टकम् चत्वारो मूर्तिभेदाश्च शिवपूर्वाः शिवार्चकाः शिवो भवो हरश्चैव मृडश्चैव तथा परः शिवस्याज्ञां पुरस्कृत्य मङ्गलं प्रदिशन्तु मे अथ विष्णुर्महेशस्य शिवस्यैव परा तनुः वारितत्त्वाधिपः साक्षादव्यक्तपदसंस्थितः निर्गुणः सत्त्वबहुलस्तथैव गुणकेवलः निर्गुणः सत्त्वबहुलस्तथैव गुणकेवलः अविकाराभिमानी च त्रिसाधारणविक्रियः असाधारणकर्मा च सृष्टयादिकरणात् पृथक् दक्षिणाङ्गभवेनापि स्पर्धमानः स्वयंभुवा आद्येन ब्रह्मणा साक्षात् सृष्टः स्रष्टा च तस्य तु अण्डस्यान्तर्बहिर्वर्ती विष्णुर्लोकद्वयाधिपः असुरान्तकरश्चक्रिशक्रस्यापि तथानुजः प्रादुर्भूतश्च दशधा भृगुशापच्छलादिह भूभारनिग्रहार्थाय स्वेच्छया वातरक्षितौ अप्रमेयबलो मायी मायया मोहयं जगत् मूर्तिं कृत्वा महाविष्णुं सदा विष्णुमथापि वा वैष्णवैः पूजितो नित्यं मूर्तित्रयमयासने शिवप्रियः शिवासक्तः शिवपादार्चने रतः शिवस्याज्ञां पुरस्कृत्य स मे दिष्टु मङ्गलं वासुदेवो अनिरुद्धश्च प्रद्युम्नश्च ततः परः सङ्कर्षणसमाख्याताश्चतस्रो मूर्तयो हरेः मतस्यः कूर्मो वराहश्च नारसिंहोऽथ वामनः रामत्रयं तथा कृष्णो विष्णुस्तुरगवक्त्रकः चक्रं नारायणस्यास्त्रं पाञ्चजन्यं च शारङ्गकं सत्कृत्य शिवयोराज्ञां मङ्गलं प्रदिशन्तु मे प्रभा सरस्वती गौरी लक्ष्मीश्च शिवभाविता शिवयोः शासनाद् एता मङ्गलं प्रदिशन्तु मे इन्द्रो अग्निश्च यमश्चैव निऋत्तिर्वरुणस्तथा वायुः सोमः कुबेरश्च तथेशानस्त्रिशूलधृक् सर्वे शिवार्चनरताः शिवसद्भावभाविताः सत्कृत्य शिवयोराज्ञां मङ्गलं प्रदिशन्तु मे त्रिशूलम् अथ वज्रं च तथा परशुसायकौ खड्गपाशाङ्कुशाश्चैव पिनाकश्चायुधोत्तमः दिव्यायुधानि देवस्य देव्याश्चैतानि नित्यशः सत्कृत्य शिवयोराज्ञां रक्षां कुर्वन्तु मे सदा वृषरूपधरो देवः सौरभेयो महाबलः वड्वाख्यानलस्पर्धां पञ्चगोमातृभिर्वृतः वाहनत्वमनुप्राप्तस्तपसा परमेशयोः
तयोराज्ञां पुरस्कृत्य स मे कामं प्रयच्छतु। नन्दासुनन्दासुरभिः सुशीला सुमना तथा पञ्च गोमातरस्त्वेताः शिवलोके व्यवस्थिताः। शिवभक्तिपरा नित्यं शिवार्चनपरायणाः। शिवयोः शासनाद् एव दिशन्तु मम वाञ्छितम्। क्षेत्रपालो महातेजा नीलजीमुतसन्निभः दंष्ट्राकरालवदनः स्फुरद्रक्ताधरोज्ज्वलः। रक्तोर्ध्वमूर्धजः श्रीमान् भ्रूकुटीकुटिलेक्षणः। रक्तवृत्तत्रिनयनः शशिपन्नगभूषणः। नग्नस्त्रिशूलपाशासी कपालोद्यतपाणिकः। भैरवो भैरवैः सिद्धैर्योगिनीभिश्च संवृतः। क्षेत्रे क्षेत्रे समासीनः स्थितो यो रक्षकः सताम्। शिव प्रणाम परमः शिव सद्भावभावितः। शिवाश्रितान् विशेषेण रक्षन् पुत्रानिवोरसान्। सत्कृत्य शिवयोराज्ञां स मे दिष्टु मङ्गलम्। तालजङ्घादयस्तस्य प्रथमावर्णे अर्चिताः। सत्कृत्य शिवयोराज्ञां चत्वारः समवन्तु मां। भैरवाद्याश्च ये चान्ये समन्तात् तस्य वेष्टिताः। ते अपि मामनुगृह्णन्तु शिवशासनगौरवात्। नारदाद्याश्च मुनयो दिव्या देव्यैश्च पूजिताः। साध्या नागाश्च ये देवा जनलोकनिवासिनः। विनिवृताधिकाराश्च महर्लोकनिवासिनः। सप्तर्षयस्तथान्ये वैमानिकगुणैः सह। सर्वे शिवार्चनरताः शिवाज्ञावशवर्तिनः। शिवयोराज्ञया मह्यं दिशन्तु मम काङ्क्षितम्। गन्धर्वाद्याः पिशाचान्ताश्चतस्रो देवयोनयः। सिद्धा विद्याधराद्याश्च ये अपि चान्ये नभश्चराः। असुरा राक्षसाश्चैव पातालतलवासिनः। अनन्ताद्याश्च नागेन्द्रा वैनतेयादयो द्विजाः। कूष्माण्डाः प्रेतवेतालाग्रहा भूतगणाः परे। डाकिन्यश्चापि योगिन्यः शाकिन्यश्चापि तादृशाः। क्षेत्राराम गृहादीनि तीर्थान्यायतनानि च। क्षेत्राराम गृहादीनि तीर्थान्यायतनानि च। द्वीपाः समुद्रा नद्यश्च नदाश्चान्ये सरांसि च। गिरयश्च सुमेरवाद्याः काननानि समन्ततः। पशवः पक्षिणो वृक्षाः कृमिकीटादयो मृगाः। भुवनान्यपि सर्वाणि भुवनानाम् अधीश्वराः। अण्डान्यावर्णैः सार्धं मासाश्च 10 दिग्गजाः। वर्णाः पदानि मन्त्राश्च तत्त्वान्यपि सहाधिपयः। ब्रह्माण्डधारका रुद्रा रुद्राश्चान्ये सशक्तिकाः। यच्च किञ्चिज्जगत्यस्मिन् दृष्टं चानुमितं श्रुतं। यत् च किञ्चित् जगत् यस्मिन् दृष्टं च अनुमितं श्रुतं।
सर्वे कामं प्रयच्छन्तु शिवयोरेव शासनात्। अथ विद्या परा शैवी पशुपाशविमोचिनी पंचार्थ संगीता दिव्या पशुविद्या बहिष्कृता। शास्त्रं च शिवधर्माख्यं धर्माख्यं च तदुत्तरं। शैवाख्यं शिवधर्माख्यं पुराणं श्रुतिसम्मितं। शैवागमाश्च ये चान्यैकामिकाद्याश्चतुर्विधाः। शिवाभ्याम विशेषेण सत्कृत्येह समर्चिताः। ताभ्याम एव समाज्ञाता ममाभिप्रेतसिद्धये। कर्मेदमनुमन्यन्तां सफलं साध्वनुष्ठितं। श्वेताद्या नकुली शान्ताः सशिष्याश्चापि देशिकाः। तत्सन्ततिया गुरवो विशेषाद् गुरवो मम। शैवा माहेश्वराश्चैव ज्ञानकर्मपरायणाः। कर्मेदमनुमन्यन्तां सफलं साध्वनुष्ठितं। लौकिका ब्राह्मणाः सर्वे क्षत्रियाश्च विशः क्रमात्। वेद वेदांगतत्त्वज्ञाः सर्वशास्त्रविशारदाः। सांख्या वैशेषिकाश्चैव योगा नैयायिका पराः। सौरा ब्रह्मास्तथा रौद्रा वैष्णवाश्चापरे नराः। शिष्टाः सर्वे विशिष्टाश्च शिवशासनयन्त्रिताः। कर्मेदमनुमन्यन्तां ममाभिप्रेतसाधकं। शैवाः सिद्धान्तमार्गस्थाः शैवाः पाशुपतास्तथा। शैवा महाव्रतधराः शैवाः कापालिकाः परे। शिवाज्ञापालकाः पूज्या ममापि शिवशासनात्। सर्वे ममानुगृह्णन्तु शंसन्तु सफलक्रियां। दक्षिणज्ञाननिष्ठाश्च दक्षिणोत्तरमार्गगाः। अविरोधेन वर्तन्तां मन्त्रश्रेयोऽर्थिनो मम। अविरोधेन वर्तन्तां मन्त्रश्रेयोऽर्थिनो मम। नास्तिकाश्च शठाश्चैव कृतघ्नाश्चैव तामसाः। पाषण्डाश्चातिपापाश्च वर्तन्तां दूरतो मम। बहुभिः किं स्तुतैरत्र ये अपि के अपि चिदास्तिकाः। सर्वे मामनुगृह्णन्तु सन्तः शंसन्तु मङ्गलम्। नमः शिवाय साम्बाय ससुतायादिहेतवे। पंचावरणरूपेण प्रपञ्चेनावृतायते। नमः शिवाय साम्बाय ससुतायादिहेतवे। पंचावरणरूपेण प्रपञ्चेनावृतायते। ओम नमः शिवाय। ओम शिवाय नमः। इसके बाद मेरे विचार से फलश्रुति का भाग यहीं से प्रारंभ हो जाता है, जहाँ श्लोक में कहा गया है इत युक्त्वा दंडवद भूमो प्रणिपत्य शिवम शिवाम जपेत पंचाक्षरीम विद्याम अष्टोत्तर शतावराम। इस तरह से भगवान शिव और माता पार्वती के चरणों में दंडवत प्रणाम आदि करना चाहिए। 108 बार उनके मंत्र का जप आदि करना चाहिए। तो मेरे विचार से फलश्रुति यहीं से प्रारंभ हो जाता है। इसके आगे के पाठ के लिए वीडियो का तीसरा भाग अवश्य ही देखें। ओम नमः शिवाय। ओम नमः शिवाय। ओम नमः शिवाय। ओम नमः शिवाय।